अस्तु। तर्हि पुनरेकवारं भवतां समेषामपि हार्दं हार्दं स्वागतमस्ति। ध्वनिः मम सम्यक् गच्छति? आं महोदय। अस्तु। तर्हि गतदिवसे यावत् पठितवन्तः एकवारं किञ्चित् पञ्चनिमेष तस्य पुनस्मारणं कारयित्वा वयम् अग्रे चलिष्यामः। सप्तमी विभक्तिं पठितवन्तः तत्र न? तर्हि पुल्लिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे च वाक्यत्रयं भवन्तः वदन्तु। प्रायः PDF अहं प्रेषितवान् आसम्। तु शिक्षानायक भवती एव आरम्भं करोतु। आं महोदय। वृक्षे एकः चटकः अस्ति। चटका लताया चटका अस्तु। आसन्दे एकः लेखनी स्थापिता। एका लेखनी मंदिरे देवाः वसन्ति। अस्तु, चलतु अग्रिमे वदिष्यति आनन्दकुमारी कैप्टन महोदय। महोदय। वृक्षे फलानि सन्ति। उत्पीठिकायां कुक्कुरः अस्ति। मम गृहे चत्वारि सङ्गणकानि पञ्चपर्यन्तं तु पूर्वं संख्यायाः उल्लेखं न कुर्वन्ति चेत् चतुर्पर्यन्तं, यतोहि चतुर्सङ्ख्यात्मकं लिङ्गभेदः भवति न। अतः अनन्तरं वदिष्यन्ति, नाम ये पठितवन्तः पूर्वं तु ते तु वक्तुं शक्नुवन्ति, किन्तु आरम्भे समस्या भवति, अन्यथा अहं पुनः बोधयिष्यामि एकः न एका अथवा एकः, तदा समस्या भवितुं शक्नोति। अतः प्रयासः भवेत्, नास्ति चेत् समस्या नास्ति, बोधयिष्यामि अहं यत्र त्रुटिः भवति, किन्तु प्रथमः प्रयासः भवताम् एवं भवेत् यत् तत्र केवलं पञ्चतः अग्रे अथवा संख्यां वदामः एव, न आवश्यकता नास्ति। चलतु, शोभनं। रीता महोदय। द्रोण्याः जले अस्ति। द्रोण्यां जलम् अस्ति। द्रोण्यां जलम् अस्ति। रामः गृहे अस्ति। अस्तु। चमचः स्थालिकायाम् अस्ति। चमचः न, चमसः। स्थालिकायाम् अस्ति। शोभनम्, उत्तमम्। निखिल महोदय। भवान् वदतु। प्रायः एतस्य जातमेव, भवान् वदतु। अद्य श्वः परश्वः शिक्षिकः अस्ति। अस्तु। स्यूते पुस्तके अस्ति। पुस्तकम् अस्ति। कूप्यां जलम् अस्ति। शोभनम्। इदानीं मनीष महोदय, भवान् दिनचर्यां वदतु। अद्य कः वासरः आरभ्य, अद्य श्वः परश्वः प्रापरश्वः, अद्य ह्यः पर्ह्यः प्रापरिह्यः। अद्य शनिवासरः, श्वः रविवासरः, परश्वः सोमवासरः, परश्वः मंगलवासरः। पर न प्र, पूर्वं पर अस्ति, अनन्तरं प्र अस्ति।
मङ्गलवासरः सम्यक्। अद्य अद्य शनिवासरः ह्यः शुक्रवासरः परह्यः गुरुवासरः परपरह्यः बुधवासरः। अस्तु, अग्रिमे वदिष्यति मीनाशाह महोदया दिनचर्या विषये। ह्यः अपि उक्तवती, अद्यापि। प्रथमम् अहं त्रीणि वाक्यानि वक्तुम् अस्तु इच्छामि। अस्तु। वयं श्रीराममन्दिरे गतवन्तः। महिलाः पाकशालायां गत्वा शीघ्रं भोजनं पचितवत्यः। सर्वे मित्राः विद्यालये श्वः गमिष्यन्ति। सर्वाणि मित्राणि, मित्रं नपुंसकलिङ्गे। सर्वाणि मित्राणि। नपुंसकलिङ्गे मन्ये एवं भवन्ति यत् पुरुषः अपि भवितुं शक्नोति, महिला अपि मित्रम्, अतः चिन्तितवन्तः ओ पृथक् कुर्मः। मम चिन्तनमिदानीं नाम एवमेव भावाः आगच्छन्ति, केषामपि टीका कोऽपि करोति चेत् आवश्यकं नास्ति यत् तस्य चिन्तनं सम्यक् एव स्यात्। यथा शङ्कराचार्यमहोदयः द्वैतवेदान्तं लिखितवान्, अनन्तरं विशिष्टाद्वैत द्वैताद्वैत इत्यादयः सिद्धान्ताः लिखिताः। कथनस्य अस्य आवश्यकं नास्ति यत् मम चिन्तनं सम्यक् एव, किन्तु चलतु। अग्रे संख्या इत्यादिकविषये तु जातमेव आसीत्, तर्हि द्वितीये चलन्तु। तर्हि इदानीम् अद्य अग्रे चलिष्यामः। गणेशः पूजार्थं मन्दिरं गच्छति। गणेशः किमर्थं मन्दिरं गच्छति? गणेशः पूजार्थं मन्ये कश्चित् दूरवाणीद्वयं संस्थाप्य उपविष्टवान् अस्ति, यतः इको सौण्ड् भवति। अथवा यस्मात् भवति सः म्यूट् कृत्वा एव श्रवणं कुर्यात्, अन्यथा एकवारं पुनः लेफ्ट् पुनः आगच्छन्तु। इदानीं केवलं पदाभ्यासं कुर्मः, अनन्तरं वाक्यं। सेवा सेवार्थं, सेवा वदन्तु। भवन्तः सेवार्थमेव, अहं सेवा इति वदामि, भवन्तः परिवर्त्य वदन्तु न। सेवा सेवार्थं, परीक्षा परीक्षार्थं, तृप्तिः तृप्त्यार्थं, आर्थं न अर्थमेव, तृप्त्यर्थं यणसन्धिः भविष्यति। भ्रमणं भ्रमणार्थं, सम्यक्। तरणं तरणार्थं, सम्यक्। इदानीं अभ्यासं पश्यामः, अनन्तरं भवन्तः वाक्यानि वदिष्यन्ति। यथा गणेशः पूजार्थं मन्दिरं गच्छति। कः किमर्थं गच्छति, किं कर्तुं गच्छति? नाम तत्र चतुर्थी विभक्तेः यत्र प्रयोगः भवति तत्र वयम् अर्थम् इति योजयित्वा चतुर्थी विभक्तिं कर्तुं शक्नुमः। अत्र पूजाय मन्दिरं गच्छति तदपि समीचीनं, क्षम्यतां, पूजायै न, सेवायै, परीक्षायै न। किन्तु पुल्लिङ्गे भवति तथैव, यथा भ्रमणं तु भ्रमणाय, तरणं तरणाय, तृप्तिः तृप्तये तु एवमेव चतुर्थी विभक्तिः अपि भवति। किन्तु सरलरूपेण तत्र अर्थम् इति योजयित्वा चतुर्थी तत्कृतार्थेन बहुलेन एकं सूत्रमपि अस्ति। समासे यदा समासं पठिष्यन्ति भवन्तः, कदाचित् सायङ्काले किञ्चित् समयं प्राप्य समासं कारकं च, बहु महत्त्वपूर्णः अयं विषयः अस्ति, पाठयिष्यामि। तु तस्मिन्
ज्ञानं भविष्यति तत्र अस्ति लिखितम् अर्थम् इति चतुर्थी तत्पुरुष समासे अर्थम् इति योजयित्वा चतुर्थी विभक्तिम् अपि कर्तुं शक्नुमः सेवा सेवार्थं किमर्थम् आश्रमं गच्छति सेवार्थम् आश्रमं गच्छति अत्र ध्यानः एवं दातव्यः ध्यानम् एवं दातव्यं यत् आश्रमः अस्ति वदति न अत्र अस्ति विद्यते भवति योगे प्रथमा एव भविष्यति प्रातिपदिकं प्रातिपदिकार्थ एव किन्तु यदि तत्र वाक्यमस्ति कर्म अभवत् यतोहि तत्र चतुर्थी विभक्तिः अपि भविष्यति कर्म अपि भविष्यति न तदा तत्र किं करणीयं सेवार्थम् आश्रमं गच्छति न गणेशः सेवार्थम् आश्रमं गच्छति अतः किमर्थम् आश्रमं गच्छति सेवार्थम् आश्रमं गच्छति ज्ञातवन्तः तर्हि भवन्तः एवमेव एकम् एकं वाक्यं वदन्तु एकः प्रश्नः अस्ति परीक्षा भवति परीक्षार्थं तृप्ति किमर्थं तृप्तये भवति तृप्त्यर्थं तृप्तये किम चतुर्थी विभक्ति परीक्षायै तदा अत्र तृप्त्यर्थं यथा मुनिः मुनये न तु तृप्तये चतुर्थी साक्षात् चतुर्थी विभक्तिं कुर्मः तदा अस्तु हाँ अग्रे चलामः तर्हि वाक्यं वदन्तु कः वदिष्यति गीता महोदय आं महोदय अहं भोजनार्थे पाकशालां गच्छामि भोजनार्थं लेखनार्थे लेखनार्थं लेखनार्थे न लेखनार्थं लेखनार्थं लेखनीम् इच्छामि सम्यक् मीना महोदया अहं तरणार्थं नदीं गच्छामि तरणार्थं नदीं गच्छति इदानीं मास्तु स्वास्थ्यं समीचीनं नास्ति भवत्याः अन्यः कः अस्ति साक्षी महोदया अहं बुभुक्षार्थं भोजनं करोमि बुभुक्षार्थं भोजनार्थं भोजनं पचामि एवं बुभुक्षार्थं सम्यक् किन्तु किञ्चित् सम्यक् न भाति मां न जाने सम्यक् अस्ति वा न वाक्ये दोषः नास्ति रीता महोदया अहं भ्रमणार्थम् उद्याने अस्ति उद्यानं गच्छामि उद्यानं गच्छामि शिक्षा नायक अहं दर्शनार्थं तीर्थाटनं करोमि दर्शनार्थं तीर्थाटनं करोति अस्तु निखिल महोदय अहं धनोपार्जने व्यवसाये गच्छति धनोपार्जनार्थं किं करोति व्यवसायं करोमि गच्छति व्यवसायं करोमि व्यवसायं करोमि चलन्तु अग्रे मनीष महोदय अहं कार्यार्थं कार्यालये गच्छति कार्यालयं गच्छामि चलन्तु अग्रे वदिष्यति स्मिता महोदया भवती किमर्थं मन्दिरं गच्छति अहं सेवार्थं मन्दिरं गच्छति गच्छामि अहं गच्छामि अन्यः गच्छति सम्यक् बोलना दुसरं वदतु
वदतु महोदय, वदतु। चलतु अग्रे। ध्वनिः न गच्छति किं मम? आगच्छतु गुरुदेव, आगच्छतु। अहम् अचिन्त्य मध्ये मध्ये अत्र अन्तर्जालीया समस्या अस्ति, अतः एव चिन्तितवान्। एवं तु सम्यकम् आगच्छतु। चलन्तु तर्हि अग्रे चलामः। इदानीं कुतः इत्यस्य पाठनं न जातं न, यतोहि अत्र द्वितीय तृतीय दिवसस्य मम पार्श्वे इदानीं पीपीटी। एक निमेष, अन्विषामि। किं पश्यति, कं पश्यति, एतत् सर्वं न पृष्टवान् न। अनन्तरम् आगच्छति युवती चन्द्रः चन्द्रम्। युवती कं पश्यति? युवती चन्द्रं पश्यति। सम्यक्, युवती चन्द्रं पश्यति। दृष्टवती। अग्रे चलामः। अग्रे अस्ति सखी। सखी यच्छति अथवा ददाति। सखी किं करोति? सखी ददाति। सखी ददाति अथवा यच्छ धातोः प्रयोगं कृत्वा सखी यच्छति। उपहारः उपहारं। सखी कं यच्छति? सखी सखी उपहारं यच्छति। आश्चर्यचकिता भवतु। बहु लघु उपहारं ददाति, एतदर्थम् अथवा उपहारं दृष्ट्वा आश्चर्यचकिता किम्? द्वयोः अपि शक्यते। एतस्याः जन्मदिवसावसरे तु अहं बृहत् उपहारं दत्तवती आसम्। एषः लघु उपहारं ददाति। अथवा कदाचित् एवमपि भवितुं शक्नोति यत् अकस्मात् आगता, न आशा न आसीत्, अतः आश्चर्यचकिता। न चित्रं दृष्ट्वा एवमेव वयं वाक्याभ्यासं कर्तुं शक्नुमः। यथा ह्यः अहम् एकं चित्रं स्थापितवान् आसम्। भ्रातृजस्य तस्मिन् इतोपि द्वौ बालकौ आस्ताम्। तु स्मिता शकड्कळे महोदया तस्मिन् सन्दर्भे एकमेकं वाक्यं लिखित्वा मम पार्श्वे प्रेषितवती। तु एवमेव चित्रं दृष्ट्वा अपि वाक्यानाम् अभ्यासः भवितुं शक्नोति। लिखति, सा लिखति। सा किं करोति? लेखः लेखं। सा कं लिखति? सम्यक्। रक्षति। सैनिकः रक्षति। सैनिकः भारतदेशं रक्षति। सैनिकः कं रक्षति? भारतदेशं रक्षति। इदानीम् अत्र पश्यन्तु, किञ्चित् अहम् अभ्यासं कारयित्वा अनन्तरं भवन्तः
वाक्यं वदिष्यन्ति। पाठः पाठं पाठं श्लोकः श्लोकं श्लोकं मन्त्रः ग्रन्थः प्रश्नः विषयः विषयं प्रकोष्ठः विदेशः विद्यालयः। इदानीं यथा पूर्वम् एवमेव वाक्यानाम् अभ्यासं कृतवन्तः दृष्टवन्तः तथैव एकमेकं वाक्यं वदिष्यामः। यथा बालकः पाठं पठति, पाठः पठति, बालकः पाठं पठति। वटुः श्लोकः पठति, किं भविष्यति? श्लोकं रटति। वटुः श्लोकं रटति अथवा श्लोकं पठति। चलन्तु तर्हि एकमेकं भवन्तः वाक्यं वदन्तु। अत्र प्रायः पदानि दत्तानि सन्ति। मीना महोदय। वटुः मन्त्रपाठनं करोति। मन्त्रपाठनं करोति, अस्तु। तावत् तस्य अपेक्षया मन्त्रपाठं करोति न, समीचीनं। शिक्षानायक। अहं प्रश्नं पृच्छामि। सम्यक्, भवती प्रश्नं पृच्छति। इदानीं साक्षी महोदय। माता प्रतिदिनं भगवद्गीतां पठति। माता प्रतिदिनं भगवद्गीतां पठति, अस्तु। स्मिता महोदय। बालकः विषयं पठति। बालकः विषयं पठति, सम्यक्। एषः तु अस्ति, किं नाम? अनयः। अस्तु। निखिल महोदय। शिवः धनं ददाति। शिवः धनं ददाति अथवा शिवः आशीर्वादं ददाति। धनं तु लक्ष्मी माता ददाति न। सर्वेषां गणविभागः अस्ति, कोऽपि उल्लङ्घनं न करोति कस्यापि। यतोहि प्रथमपूज्यः गणेशः, तर्हि कश्चित् भवतु न, गणेशस्य पूजां कुर्वन्ति एव सर्वेपि च। शङ्करः भवतु अथवा अन्यः कश्चित्। गोपालकृष्ण महोदयः अस्माकं नित्यं संस्कृतभाषां पाठयति। अस्माकं कृते संस्कृतभाषां पाठयति। सम्यक्, शोभनम्। आनन्दकुमारी कैप्टन महोदय। आं महोदय। सखी पुष्पं सखी ग्रन्थं पठति। सखी ग्रन्थं पठति। पुष्पमपि भवितुं शक्नोति स्म। सखी पुष्पं चिनोति। आं महोदय। चलन्तु। स्मिता महोदय। बालकः प्रतिदिनं विद्यालयं गच्छति। अद्य न गतवान्। बोल। अद्य न गतवान् बालकः। अद्य अवकाशः अस्ति किम्? मम नातु अस्ति। आं जानामि, अद्य विद्यालयं न गतवान् सः। अवकाशः अस्ति किम्? परीक्षामस्ति। अस्तु, परीक्षा अस्ति। चलतु, शोभनम्। अग्रे अस्ति वाक्यं, देवः अस्ति, बालकः नमति। बालकः देवं नमति। देवः अस्ति, बालकः अस्ति। द्वितीयवाक्यम् अनन्तरं प्रथमवाक्यं यदस्ति तस्य कर्म मध्ये कुर्मः न, अथवा एवमपि कर्तुं शक्नुमः। बालकः नमति, देवः अस्ति। बालकः
देवं नमति। किमपि कुर्वन्तु, यत् फाइनल रिजल्ट अस्ति, अन्तिमरूपेण यः परिणामः सः सम्यक् स्यात्। अद्य न जाने सर्वे शयनं कुर्वन्तः सन्ति अथवा किम्, अद्य संख्या बहु न्यूना अस्ति। अहं तु रात्रौ प्रायः 2 शयनं कृतवान् आसम्, किन्तु उत्थितवान्। भवतु, चिन्ता नास्ति। तर्हि इदानीं वाक्याभ्यासं करिष्यामः। गीता महोदय। आं महोदय। देवः अस्ति, बालकः नमति, बालकः देवं नमति, आपणः अस्ति, बालिका गच्छति, बालिका आपणं गच्छति। पर्याप्तं पर्याप्तं। शिक्षा नायक। रोटिका अस्ति, युवकः खादति, युवकः रोटिकां खादति। अस्तु, मनीष महोदय। मनीष महोदय। गीतम् अस्ति, माता गायते, माता गीतं गायते। गायते न गायति। गायते। इदानीं सम्यक् भविष्यति। अग्रिमे वदिष्यति निखिल महोदय। लोकः अस्ति, शिक्षकः वदति, शिक्षकः श्लोकं वदति। सम्यक्, शोभनम्। साक्षी उपाध्याय महोदय। भोजनम् अस्ति, भगिनी पचति, भगिनी भोजनं पचति। शोभनम्। अग्रे वदिष्यति अनयः। पुस्तकम् अस्ति, छात्रः पठति, छात्रः पुस्तकं पठति। सम्यक्, बहु शोभनम्। इदानीम् एवं वाक्यं भवन्तः दृष्ट्वा वाक्यम् उक्तवन्तः न? इदानीं वाक्यं भवन्तः स्वयमेव निर्माय वदिष्यन्ति न? नवीनं वाक्यं यत् अत्र लिखितं नास्ति तत् कः वदिष्यति सर्वप्रथमं? शिक्षा नायक। शाकम् अस्ति, बालिका कर्तयति, कर्तयति, बालिका शाकं कर्तयति। साक्षात् भवन्तः परिणामं वक्तुं शक्नुवन्ति न? परिणामरूपेण वाक्यं बालिका शाकं कर्तयति। सम्यक्। अग्रे गीता महोदय। आं महोदय। पुस्तकम् अस्ति, माता पठति, माता पुस्तकं पठति। भवती तु अत्र नकल कृतवती। अत्र पुस्तकम् अस्ति, छात्रः पठति, केवलं माता पठति इति उक्तवती। द्वितीयं वाक्यं निर्मातु। आं महोदय। तावत् मीना महोदय। उपहारम् अस्ति, जनकः ददाति, जनकः उपहारं ददाति। सम्यक्। किन्तु भवतां ध्यानं भवेत् यत् अत् अस्ति नाम अस् धातोः भू धातोः प्रयोगे प्रातिपदिकार्थस्य प्रयोगः भवति, नाम प्रथमा विभक्तेः। तर्हि उपहारम् अस्ति न उपहारः अस्ति न? यथा श्लोकः अस्ति, यथा अस्ति तथैव भविष्यति। अनन्तरं कर्म मध्ये भवति, अस्य स्थाने किमपि अन्यं भवति, तदा तत्र द्वितीया विभक्तिः अथवा यथा अस्ति तथा भविष्यति। किन्तु मूलरूपेण प्रातिपदिकं तदैव भवति न? आं महोदय। आम्। अग्रे वदिष्यति साक्षी महोदय। आं महोदय। सम्प्रति अहं संस्कृत सम्भाषण कक्षां करोमि। सम्भाषणं भवति, कक्षां करोमि। अहं संस्कृत सम्भाषण कक्षां करोमि। सम्यक्, उत्तमम्। अन्यः कश्चित् यः अस्ति इदानीम् एतेषां वाक्यानाम् अभ्यासं न कृतवान्, इदानीं चलन्तु अग्रे चलामः। एतस्य पीपीटी
मन्ये डिलीट् जातम् अथवा किम् अभवत् न मिलति, अतः अनेन पठनं भवति। सुरेशः कार्यालयः कार्यालयम्। इदानीं पदस्तरेभ्यासं कृत्वा वयं वाक्यानि वदिष्यामः। कार्यालयः कार्यालयं। कार्यालयः वदन्तु शीघ्रं शीघ्रं। कार्यालयं कार्यालय कार्यालयं आपणं प्रकोष्ठं विद्यालयं वित्तकोशं पुस्तकालयं चिकित्सालयं। अस्तु, तर्हि इदानीं वाक्याभ्यासं कुर्वन्तु। हस्तम् उत्थापयन्तु शीघ्रं शीघ्रम् एकमेकं वाक्यं। मीना महोदय। सुरेशः रविवासरे कार्यालयं द्वितीया विभक्ति कार्यालयं न गच्छति। कार्यालयं रविवासरे कार्यालयं गच्छति न गच्छति। अच्छा, न गच्छति। अस्तु, अहं चिन्तितवान् एकः दिवसः तु मिलति, अवकाशः। भवती वदति रविवासरे अपि गच्छतु। सुरेशः कार्यालयं रविवासरे न गच्छति। वाक्यं द्वयमपि समीचीनं, कार्यालये अपि कार्यालयमपि, किन्तु अन्तः भवति न, तदा कार्यालयं। यदा तस्य कार्यालयस्य छदि उपरि सर्वतः उपरि गच्छति तदा कार्यालये। अतः द्वितीया विभक्तेः एव प्रयोगः करणीयः। न गृहं गच्छति, गृहे न गच्छति। शिक्षा नायक। सुरेशः कार्यालयं गच्छति, अतएव आपणं न गच्छति। अस्तु, सम्यक्। मनीष महोदय। अहं पुस्तकालयं गमिष्यामि। किम्? अहं पुस्तकालयं गमिष्यामि। इदानीं गच्छामि एव करोतु, तदेव वरं न। अहं पुस्तकालयं गच्छामि। साक्षी महोदय, यतोहि पाठनं न जातं, ये न जानन्ति तेषां कृते समस्या भवितुं शक्नोति, अतः साक्षी महोदय। सुरेशः चिकित्सालयं गच्छति। सुरेशः चिकित्सालयं गच्छति। अस्तु, निखिल महोदय। अहं कार्यालयं गच्छति। अहं कार्यालयं गच्छति। गच्छति न, सः कार्यालयं गच्छति। अहं गच्छामि। गच्छामि। अहं कार्यालयं गच्छामि। सम्यक्। इदानीम् अनयः वदिष्यति। अनयः। अहम् आपणं विद्यालयं गच्छामि। पुनः एकवारं वदतु। अहम् आपणं विद्यालयं च गच्छामि। सम्यक। अस्तु, हम नवीन कुछ जोड़ेंगे तो आपको कुछ न कुछ नवीन जोड़ना होगा, अतः एव वदामि न। आरंभिके काले यदस्ति तदेव वदन्तु। अब यथा सः उक्तवान् आपणं कार्यालयं, तर्हि तत्र च इति अपि योजनीयः अव्ययः। आपणमपि गच्छति, कार्यालयम् अपि गच्छति न, बाजार और कार्यालय। अतः अग्रिमे वदिष्यति मीना महोदया हस्तम् उत्थापितवती। अहं चिन्तयामि एतस्याः स्वास्थ्यं समीचीनं नास्ति, अतः न्यूनम् अवसरं ददामि, किन्तु यदा श्रुतवान् स्वास्थ्यं समीचीनं नास्ति तदारभ्य तु इतोपि उत्साहेन वदति। तो वयं सर्वेपि कामयामहे यत् महोदयायाः स्वास्थ्यं शीघ्रं समीचीनं स्यात् भगवतः कृपया। गीता महोदय। पिता श्वः वित्तकोशं गमिष्यति। अस्तु, गीता महोदय। जननी मन्दिरं गच्छति। जननी मन्दिरं गच्छति। अच्छा, न्यूनाः जनाः भवन्ति तदा अभ्यासः अधिकः भवति। आनन्दकुमारी कैप्टन महोदय। अहं विद्यालयं गच्छामि। भवती विद्यालयं गच्छति। अस्तु, अग्रे रीता सिंह।
अहं प्रकोष्ठं गच्छामि भवती प्रकोष्ठं गच्छति, अस्तु गच्छतु। अनुष्ठा वर्मा, भवती कुत्र गच्छति? नमो नमो नमः। चिकित्सालयं न गच्छति। भवती इदानीमपि निद्रायाम् अस्ति किं? भवत्याः ध्वनिः न श्रूयते सम्यक्। चिकित्सालयं न गच्छति। चिकित्सालयः न गच्छति, न चिकित्सालयं। सुरेशः चिकित्सालयं न गच्छति। अस्तु, न गच्छेत्, का समस्या? यदि आवश्यकता नास्ति तर्हि किमर्थं गमनं तत्र? समीपे अस्ति तदा एषः, यथा एषः खादति, एषः फलं खादति। एषः किं खादति? एषः फलं खादति। बालिका भोजनं करोति। बालिका किं करोति? दृष्ट्वा तु मुखे रसः आगच्छति। यथा शृङ्गालस्य कथा आसीत् न, तथैव युवती पिबति। युवती किं पिबति? युवती जलं पिबति। सम्यक्। प्रधानमन्त्री महोदयः किं करोति? भाषणं करोति। प्रधानमन्त्री महोदयः किं करोति? योगासनं करोति। सम्यक्। बालिका किं पश्यति? कस्मात् ध्वनिः आगच्छति? अन्य ध्वनिः अपि न। आनंद कुमारी कैप्टन महोदय कृपया म्यूट करोतु। कथा कथां, शिक्षिका कथां पठति। शिक्षिका कां पठति? स्वच्छता स्वच्छतां। प्रधानमंत्री महोदयः किं करोति? स्वच्छतां करोति। इदानीं द्वितीया विभक्तेः स्त्रीलिङ्गे वयं वाक्याभ्यासं करिष्यामः। यथा गीता गीतां, कथा कथां, संहिता संहितां, पत्रिका पत्रिकां, कविता कवितां, सूचना इदानीं भवन्तः एवमेव नवीनं वाक्यं वदिष्यन्ति। लतिका पठति अथवा अन्यः अपि कश्चित् पठितुं शक्नोति न। मोहिनी, शिवानी, रक्षा, खुशी, बालकाः अपि पठितुं शक्नुवन्ति। एवं न चिन्तयन्तु यत् केवलं खुशी शिवानी रक्षा एव पठिष्यन्ति न। विकासः, सोहनः, मोहनः, निखिल महोदयः न, अन्येपि। तर्हि इदानीं कः कां पठति, किन्तु स्त्रीलिङ्गे यद् भवेत् तदेव वक्तव्यं। गीता महोदय वदतु। भगिनी वार्तां पठति। वार्ता वार्तां, भगिनी वार्तां पठति। आनंद कुमारी कैप्टन महोदय। आं महोदय। माता वेदं पठति। माता वेदं पठति। अत्र वेदः अतः पुल्लिङ्गे, इदानीं स्त्रीलिङ्गे वदतु। आकारान्त स्त्रीलिङ्गे। अनयः अहं पुस्तकं पठति। अहं पुस्तकं पठामि। अहम अस्ति चेत पठामि। अन्यः दूसरे कोई है तो पठति। मैं हूँ तो पठामि न। भवान् वदतु अत्र एतेषु किमपि वाक्यम्।
स्त्रीलिङ्गे प्रयोगं कृत्वा स्मिता पुस्तकं पठति। अस्तु, सुनीता पुस्तकं पठति। चलतु, चिन्ता नास्ति। गीता महोदय। सखी कवितां लिखति। सखी कवितां लिखति। मनीष महोदय। सः सूचनां सः सूचनां ददति। ददाति। सूचनाः भवति तदा ददति। जी जी ते ददति। तत्र कर्तानुसारं क्रियायाः तत्र भविष्यति न, अथवा क्रियायाः अनुसारं कर्ता, यत्किमपि चिन्तयन्तु। अग्रे अस्ति सम्मार्जनम्।